नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं चतुर्दश सर्गः। सुग्रीवगर्जनम्। सर्वे ते त्वरितं गत्वा किष्किन्धां वालिपालितां वृक्षैरात्मानमावृत्य व्यतिष्ठन् गगने वने। विस्तार्य सर्वतो दृष्टिं कानने काननप्रियः सुग्रीवो विपुलग्रीवः क्रोधमाकरयद्भृशं। ततः स निनदं घोरं कृत्वा युद्धाय शाक्वयन् परिवारैः परिवृतः नादैर्बिन्दन्निवाम्बरं गर्जन्निव महामेघः वायुवेगपुरःसरः अथ बालार्गसदृशः। दृप्तसिंहगदिस्तथा दृष्ट्वा रामं क्रियादक्षं सुग्रीवो वाक्यमब्रवीत्। हरिवागुरया व्याप्तं तप्तकाञ्चनतोरणां प्राप्तास्मध्वजयन्त्राढ्यां किष्किन्धां वालिनः पुरीं। प्रतिज्ञाया त्वया वीर कृता वालिवदे पुरां। सफलां तां कुरु क्षिप्रं लतां कालयिवागतः। एवमुक्तस्तु धर्मात्मा सुग्रीवेण स राघवः। तमतोवाच सुग्रीवं वचनं शत्रुसूदनः। कृताभिज्ञानशिघ्नस्त्वम् अनया गजसाह्वयां लक्ष्मणेन समुत्पाट्य यैषा कण्ठे कृता तव। शोभसे ह्यधिकं वीर लतया कण्ठसक्तया विपरीत इवाकाशे सूर्यो नक्षत्रमालयाम्। अद्य वालिसमुत्तं ते भयं वैरं च वानर। एकेनाहं प्रमोक्ष्यामि बाणमोक्षेण संयुगे। मम दर्शय सुग्रीव वैरिणं भ्रातृरूपिणम्। अद्य वाली विनिहतः वनपांसुषु वेष्टते। यदि दृष्टिपथं प्राप्तः जीवन् स विनिवर्तते। ततो दोषेण मा गच्छेत् सद्यो गर्हे च मां भवान्। प्रत्यक्षं सप्तते सालाः मया बाणेन धारिताः। तेनावेहि बलेनाद्य वालिनं निहतं मया। अनृतं नोक्तपूर्वं मे वीरकृच्छ्रेऽपि तिष्ठताम्। धर्मलोपपरीतेन न च वक्ष्ये कथञ्चन। सफलां च करिष्यामि प्रतिज्ञां जहि सम्भ्रमं। प्रसूतं कलमं क्षेत्रे वर्षेणेव शतक्रतुः। तदाह्वाननिमित्तं त्वं वालिनो हेममालिनः। सुग्रीव कुरुतं शब्दं निष्पतेद्येन वानरः। जितकाशी बलश्लाघी त्वया चादर्शितः पुरां। निष्पदिश्यत्यसङ्गेन वाली स प्रियसंयुगः। रिपूणां दर्शनां शूराः मर्शयन्ति न संयुगे। जानन्तस्तु स्वकं वीर्यं स्त्रीसमक्षं विशेषतः। स तु रामवच श्रुत्वा सुग्रीवो हेमपिङ्गलः। ननर्दक्रूरनादेन विनिर्बिन्दन्निवाम्बरं। तस्य शब्देन वित्रस्ता गावो यान्ति हतप्रभाः। राजदोषपरामृष्टाः कुलस्त्रिय इवाकुलाः। द्रवन्ति च मृगा शीघ्रं भग्ना इव रणेहयाः। पतन्ति च खगा भूमौ क्षीणपुण्या इव ग्रहाः। ततः स जीमुतगणप्रणातः नादं ह्यमुञ्च त्वरया प्रतीततः। शूर्यात्मजः शौर्यविवृद्धतेजाः सरित्पतिर्वानिलचञ्चलोर्मिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे
सुग्रीवगर्जनं नाम चतुर्दश सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।